जय जय श्री जगन्नाथ। नीलाद्रो अवघनरुचिरं संयुतं चाग्रजेन भद्राया वामभागे रथचरणयुतं ब्रह्मरुद्रेन्द्रवन्द्यं वेदानां सारमीशं स्वजनपरिवृतं ब्रह्मदारुं भजेऽहम्। नमस्ते परमार्थं स्तमेवेको भवाप्यय विवर्जितः नित्यानन्दस्वरूपं त्वां विन्दते गतागतपथे शान्ता सुखभागं कदाच अनुकम्पयमानाथं सुदीनं शरणागतं मूढं दुष्कृतकर्माणः पतितं भवसागरे। पुण्यस्तं तदश्रुतं बन्धुब्रह्माण्डो नाथ वर्तते स्वकर्तव्यापिनोऽपि दीननाथ दयालुकः। योगक्षमाभिसन्धान ये मूढास्तौ उपासते लीला विमुक्तिदं देव्ये तन्मया परिमोहिता। नारायण पितृनाम कीर्तितं त्वजगुत्सया वयोर्धिक जगन्नाथ चतुर्वर्गेकसाधनम्। त्वं त्वातिस्ते पृथक् यज्ञे स्तास्तसिद्धि प्रयच्छसि त्वमेकं शरणं येन्यमुक्तिप्रदो देवा शास्त्रेषु परिनिष्ठिता। तन्मे प्रसिद्ध भगवान् पदपङ्कजन्ते भक्ते दृढा वितरणाथ भवाति धर्मार्थं मनिर्चेयौ कुमाति प्रगृहीतवान्।